ओम श्रीगुरुभ्यो नमः। हरिः ओम्। प्राक्कक्षायां वस्तुपक्षानुरोधेन प्रवर्तननिवर्तनसाधारण्येन व्यापारादौ एव शक्तिः स्वीक्रियते इत्येवं पक्षः अस्माभिः अवलोकितः आसीत्। तत्र व्याख्यानम्। एतच्च विधिस्थले प्रवर्तना निषेधस्थले निवर्तना च लिङ्गा बोध्यते। निवर्तना च विजातीययत्नरूपा इत्याश्रित्य उक्तम्। वस्तुतस्तु लोकवेद उभयसाधारण्येन व्यापारत्वावच्छिन्ने लिङ्गः शक्तिः तथा विधिनिषेध उभयसाधारण्येन व्यापारत्वावच्छिन्ने लिङ्गः शक्तिः प्रवर्तना च न विजातीयत्वरूपा किन्तु प्रवृत्त्यभावरूपैव सा इति स्वसिद्धान्तमुद्घाटयति वस्तुतस्तु इति। वस्तुतस्तु पक्षः किमर्थमारब्धः इत्येवम् अत्र निरूपणं कृतम्। विधिस्थले प्रवर्तना निषेधस्थले निवर्तना च लिङ्गा बोध्यते। पूर्वं यत् पक्षद्वयं निरूपितं तत्र एवं विधिस्थले प्रवर्तना बुध्यते निषेधस्थले च निवर्तना बुध्यते लिङ्गा बुध्यते इत्येवं भेदः अभिप्रेतः आसीत्। पृथक् पृथक् प्रवर्तनात्वेन प्रवर्तना निवर्तनात्वेन इत्यादि पक्षमाश्रित्य तथा उक्तम्। निवर्तना च विजातीययत्नरूपा इत्याश्रित्य उक्तम्। निवर्तना नाम कीदृशी इति चेत् विजातीययत्नरूपा। प्राक् कक्षायाम् अस्माभिः दृष्टमस्ति यत् विजातीययत्नः नाम प्रवृत्तिः निवृत्तिः जीवनयोनियत्नः इति त्रिविधा इति यथा उच्यते तथा अनुरोधेन विजातीययत्नः एव निवृत्तिः इत्येवं पक्षमाश्रित्य तदुभयोः अत्र निराकरणं क्रियते। वस्तुतस्तु लोकवेद उभयसाधारण्येन व्यापारत्वावच्छिन्ने लिङ्गशक्तिः लोके वा भवतु वेदे वा भवतु तत्रापि उभयसाधारण्येन व्यापारत्वावच्छिन्नं बुध्यते इत्येवम्। विधिनिषेध उभयसाधारण्येन व्यापारत्वावच्छिन्ने लिङ्गशक्तिः तत्रापि लोकवेदसाधारण्येन व्यापारत्वावच्छिन्ने शक्तिः विधिनिषेधोभयसाधारण्येनापि व्यापारत्वावच्छिन्ने शक्तिः इत्येवम् इति सर्वांशे साधारण्यं लोकवेदसाधारण्यं तत्रापि पुनः विधिनिषेधसाधारण्येन इत्येवम्। निवर्तना च न विजातीयत्वरूपा किन्तु प्रवृत्त्यभावरूपा एव। अत्र वस्तुतः निवर्तना इति न लेखनीयमासीत् निवृत्तिः इति लेखनीयमासीत्। इतः ऊर्ध्वं ग्रन्थकाराः सर्वत्र निवर्तनाम् इति लिखित्वैव एतत् कुर्वन्ति। निवर्तना अन्या निवृत्तिरन्या अनुकूलव्यापारः निवर्तना अस्ति। निवर्तना अग्निं न स्पृश इत्यत्र मातृसमवेत इच्छा निवर्तना निवृत्तिश्च शिशुसमवेत प्रवृत्त्यभावः शिशौ विद्यमानः प्रवृत्त्यभावः इव निवृत्तिः। अतः तत्र निवर्तना अन्य निवृत्तिः अन्य परन्तु अत्र एवं निरूप्यमाणमस्ति। अस्तु यतोहि अयमंशः मूले नास्ति मूले प्रवृत्त्यभावनिवृत्त्योर्वा न भेदः इत्यस्ति किन्तु प्रवृत्त्यभावरूपा एव सा। प्रवृत्त्यभावः निवृत्तिः निवर्तना नास्ति इदं मनसि निधेयं प्रवृत्त्यभावानुकूलव्यापारः निवर्तना अस्ति इति अस्ति। अस्तु इति स्वसिद्धान्तमुद्घाटयति वस्तुतस्तु इति। प्रथमः न असमभिव्याहारस्थले प्रवर्तनालिङ्गर्थः तत्समभिव्याहारे निवर्तना सः इत्यंशं दूषयति। अनेकशक्तिकल्पना पत्तेः न असमभिव्याहारस्थले प्रवर्तनालिङ्गर्थः तत्समभिव्याहारे निवर्तना इत्येवं प्रथमः इत्यपेक्षया प्रथमतः इति तत्र स्यात् द्रष्टव्यम् इति। एकत्र प्रवर्तना बुध्यते अपरत्र निवर्तना बुध्यते नै समभिव्याहारस्थले निवर्तना तन्नास्ति चेत् प्रवर्तना इत्याद्यंशः यः निरूपितः तत्र उच्यते।
सः न समीचीनः अनेकशक्तिकल्पनापत्तिरस्ति गौरवं स्यात् इत्येव अयमर्थः लिङ्गः प्रवर्तनायां निवर्तनायां वा न पृथक् शक्तिः गौरवात् पृथक् पृथक् शक्तिर्मास्तु किन्तु प्रवृत्त्यनुकूलव्यापारात्मिकायां प्रवर्तनायां शक्तिः स्वीक्रियते प्रवृत्त्यनुकूलव्यापारात्मिक प्रवर्तन तस्यां शक्तिः स्वीक्रियते तत्र प्रवृत्तेः आख्यातलभ्यत्वात् अनुकूलत्वस्य संसर्गलभ्यत्वात् अन्यलभ्यत्वेन अनन्यलभ्ये केवलव्यापारमात्रे शक्तिः पर्यवस्यति प्रवृत्त्यनुकूलव्यापारे शक्तिः इति प्रवृत्तिः आख्यातेन लभ्यते अनुकूलत्वं प्रयोजकत्वम् इत्यादि सर्वं संसर्गमर्यादया लभ्यते तर्हि तत् शक्तिकुक्षौ अन्तर्भावनीयमिति नास्ति अवशिष्यते व्यापारः तस्मात् व्यापारमात्रे शक्तिः इत्येवं पर्यवस्यति इति तस्य च व्यापारस्य यथैव नयः असत्त्वे प्रवृत्तिप्रयोजकत्वात् प्रवर्तनात्वेन अभियुक्तानां व्यवहारः तथैव नयः सत्त्वे प्रवृत्त्यभावप्रयोजकत्वात् निवर्तनात्वेन व्यवहारः इति एवं तत्र इदानीं व्यापारमात्रे शक्तिरित्युक्तं भवति स च व्यापारः यदि नै नास्ति वाक्ये नै यदि नास्ति तर्हि प्रवृत्तिप्रयोजकत्वेन अवधार्यते इति कृत्वा प्रवर्तनात्वेन अभियुक्ताः तत्र व्यवहारं कुर्वन्ति व्यापारः यः अस्ति स च प्रवर्तनात्वेन रूपेण बुध्यते इति व्यवहरन्ति तदुत्तरकाले यदि नै वर्तते तदुत्तरकाले इति न पुनः यदि यदि कस्मिंश्चित् वाक्ये नै वर्तते तर्हि तत्र प्रवृत्त्यभावप्रयोजकत्वं बुध्यते नैवशात् अभावः प्रवृत्तौ अन्येति तादृश अभावप्रयोजकत्वं व्यापारस्य अवगम्यते इति कृत्वा सेव व्यापारः निवर्तन इत्युच्यते तावदेव अतः विशेषः नास्ति इत्येवम् तदेतदाह लिङ्गादेः प्रवर्तनानिवर्तनासाधारणव्यापारादावेव शक्तिर्भवतु इत्येवम् अतः पृथक् पृथक् शक्तिरित्यादि मास्तु व्यापारः एकः एव इत्येवम् निवर्तना विजातीययत्नरूपा इति द्वितीयांशं निराकरोति अत्र निवर्तना इति न निवृत्तिः इति वक्तव्यम् अस्तु निवर्तना विजातीययत्नरूपा इति द्वितीयांशं निवृत्तिः इति स्वीक्रियते विजातीययत्नरूपा निवृत्तिः इत्यंशं निराकरोति प्रवृत्त्यभावनिवृत्त्योर्वा इति गौरवाच्चेति किञ्च षष्ठे तन्त्ररत्ने भावनारूपविषयस्य ऐक्यात् न विषयकृतः भेदः विधिनिषेधयोः किन्तु प्रेरणानिवारणा स्वरूपकृतः एव भेदः इत्युपपाद्यते गौरवमस्ति इति पूर्वं निरूपितम् अन्यदपि दूषणमुच्यते किञ्च इति फलमुखगौरवं न दोषः इत्यङ्गीक्रियते तर्हि किञ्च इति एवम् अन्यदपि दूषणमेव षष्ठे तन्त्ररत्ने तन्त्ररत्नग्रन्थे षष्ठे अध्याये भावनारूपविषयस्य ऐक्य न विषयकृतः भेदः विधिनिषेधयोः तत्र विधिस्थले वा भवतु निषेधस्थले वा भवतु भावना एका एव वर्तते भावना नाम आर्थभावना न भिद्यते भावनारूपविषयस्य ऐक्यं वर्तते अतः विधिनिषेधयोः विषयप्रयुक्तः भेदः इति न भवति तर्हि कथं भेदः किन्तु प्रेरणानिवारणा स्वरूपकृतः एव भेदः इत्युपपादितम् स्वरूपतः एव भेदः अस्ति विधिनिषेधमा विषयमादाय भेदः वक्तव्यः इति नास्ति स्वरूपानुरोधेनैव भेदः अस्ति इत्येव अन्यथा अयं घटः इति ज्ञानस्य अयं पटः इति ज्ञानस्य च भेदः कथम् अवधार्यते द्वयोः ज्ञानयोः इति चेत् विषयानुरोधेन भेदः वक्तव्यः भवति विषयः भिन्नः भिन्नः तस्मात् ज्ञानमपि भिन्नं भिन्नम् इति वक्तव्यम् इति नाम तद्व्यक्तिभेदः लोकेस्य सामान्यतः
अत्र भावनारूपविषयः एकः एव वर्तते। व्यक्तिभेदो नाम तत्र यागादिर्भिद्येत। तथापि मुख्यविषयीभूता या भावना सा तु एका एव वर्तते इति तथा विषयकृतभेदः वक्तुं न शक्यते चेदपि स्वरूपतः एव तयोर्भेदः अस्ति इति तन्त्ररत्ने षष्ठाध्याये उपपादितमस्ति। त्वद्रीत्याश्रयणे नाम त्वद्रीत्या नाम एतत् निवृत्तिः विजातीययत्नरूपा इत्येवं स्वीक्रियते चेत् निवर्तन इति न निवृत्तिः प्रवृत्तिः निवृत्तिः जीवनयोनि यत्नः इत्येवं रूपेण निवृत्तिः भावपदार्थः इत्यादि यदि स्वीक्रियते त्वद्रीत्याश्रयणे विधिस्थले प्रवृत्तिर्विषयः निषेधस्थले निवृत्तिर्विषयः इति विषयभेदेनापि तयोर्भेदसिद्धौ तन्त्ररत्ने कृतम् उपपादनं मन्दमेव स्यात्। अतः मीमांसकानाम् एवम् अभिप्रायः नास्ति तन्त्ररत्नकारैः तथा उक्तम्। त्वद्रीत्याश्रयेण यदि प्रवृत्तिः प्रवृत्त्यभावः निवृत्तिः अनयोः भेदः निवृत्तिः गुणान्तरम् इति यदि स्वीक्रियते तर्हि विधिस्थले प्रवृत्तिर्विषयः इति भवति निषेधस्थले निवृत्तिर्विषयः इति भवति। तर्हि विषयभेदकृतः एव भेदः कयोः प्रेरणानिवारणयोः विषयानुरोधेनैव भेदः सिद्ध्यति स्वरूपकृतभेदादिपर्यन्तगमनम् अनपेक्षितं स्यात् इति। अतः तयोर्भेदसिद्धौ विषयभेदेनापि तयोर्भेदसिद्धौ विषयः अत्यन्तं भिन्नः विधिस्थले प्रवृत्तिः गुणान्तरं निषेधस्थले निवृत्तिः प्रवृत्त्यपेक्षया अन्यः गुणः प्रवृत्तिनिवृत्तिभेदेन अत्यन्तं भिन्नः विषयः अस्ति इति कृत्वा विषयभेदेनैव प्रेरणानिवारणयोः भेदः वक्तुं शक्यते परन्तु विषयस्य ऐक्यादित्यपि उक्तं स्वरूपकृतभेदः इत्यपि उक्तम् अतः तदुपपादनं मन्दं स्यात्। किञ्च तस्य धर्मत्वापत्त्या व्रतशब्दवाच्यत्व अनिवारणात् नेक्षेतोद्यन्तमादित्यमित्यादौ निवृत्तेरेव विधेयत्वस्य सुवचत्वात् सङ्कल्पलक्षणा सिद्धान्तः व्याकुप्येत। अस्तु तैः कृतम् उपपादनं मन्दं स्यात् इति कृत्वा अस्माभिः इदम् अवधारणीयम् इत्यादि कथं निर्बन्धः निवृत्तिः गुणान्तरं न इत्यादि तत्र तेषां भ्रमः स्यादित्येवमपि कदाचित् स्यात् उपपादनं स्यात्। अतः अन्यदपि उच्यते सकलमीमांसकानां यः सिद्धान्तः सोऽपि तत्र विरुध्येते इति। किञ्च तस्य धर्मत्वापत्त्या यदि अयं निवृत्तिः पदार्थः अतिरिक्तः पदार्थः इति यदि स्वीक्रियते भावरूपपदार्थः इति प्रवृत्तवेव अन्तर्भवति न प्रवृत्तौ न क्षन्तव्यः कृतौ एव अन्तर्भवति कृतिः त्रिविधा प्रवृत्तिः निवृत्तिः जीवनयोनि यत्नः इति कृतौ एव अन्तर्भवति इति यदि उच्यते तर्हि तस्यैव धर्मत्वं वक्तुं शक्यते। एवं किञ्चित् फलजनकत्वम् अस्ति इति कृत्वा अभावश्चेत् अभावस्य जनकत्वं न भवति इत्येवं वेदबोधित इष्टसाधनत्वं नरकाभावसाधकत्वम् अस्य अस्ति इति कृत्वा धर्मत्वम् आपद्येत। अस्तु धर्मत्वमित्याद्यपेक्षया भावत्वम् इति वा वक्तुं शक्यते भावत्वं स्यात् भावत्वमस्ति इति कृत्वा व्रतशब्दवाच्यत्व अनिवारणात् व्रतशब्देन अनुष्ठेयं किञ्चित् कर्म उच्यते अत्र निवृत्तिः भावपदार्थः अस्ति अभावः नास्ति। नेक्षेतोद्यन्तमादित्यमित्यादौ निवृत्तेरेव विधेयत्वस्य सुवचत्वात् अतः अत्र निवृत्तिरेव विधीयते इत्यपि वक्तुं शक्यते यतोहि भावपदार्थः अस्ति व्रतशब्दवाच्यत्वं न वार्यते व्रतशब्दस्य अनुष्ठेयम् इत्येवम् अर्थः भवति। निवृत्तिः तथा इदानीं भावपदार्थः जातश्चेत् अनुष्ठेयत्वादिसम्बन्धः आयाति अतः तत्र नेक्षेतोद्यन्तमादित्यमित्यत्र अभावः यदि उच्यते तर्हि तथा तस्य व्रतमित्युपक्रमविरोधः स्यादित्याद्युक्तं सादृश उपक्रमविरोधो न भवति इदानीं निवृत्तिः अनुष्ठेयपदार्थः अस्ति तथा विधेयत्वस्य सुवचतो तर्हि नेक्षेतोद्यन्तमादित्यमित्यादौ निवृत्तिरेव विधेयत्वं द्वेन स्वीकर्तुं शक्यते तथा सति सङ्कल्पलक्षणा सिद्धान्तः व्याकुप्येत। नेक्षेतोद्यन्तमित्यादिषु स्थलेषु
उद्यन्तमादित्यं नेक्षे इति सङ्कल्पे तात्पर्यमस्ति। सङ्कल्पे लक्षण सङ्कल्पः विधीयते इत्येवं सिद्धान्तः अस्ति। तादृशसिद्धान्तस्य भङ्गः भवति। सिद्धान्तः व्याकुप्येत इति निवृत्तिः अतिरिक्तः पदार्थः प्रवृत्त्यभावापेक्षा इति यदि स्वीक्रियते चेत् अतः प्रवृत्त्यभावस्यैव निवृत्तिपदार्थत्वं युक्तम् इति। व्यापारत्वस्य सखण्डत्वपक्षे आह अतिप्रसक्तमिति अखण्डत्वपक्षे आह अनतिप्रसक्तं वा इति। व्यापारत्वं पूर्वं प्रथमप्रवर्तना स्थले विचारः यदा कृतः तत्काले अतिप्रसक्तं सखण्डोपाधिव्यापारत्वं शक्यतावच्छेदकमित्यासीत्। तस्मिन् पक्षे अतिप्रसक्तम् अनतिप्रसक्तं एतत् अतिप्रसक्तमिति। द्वितीयपक्षः आसीत् प्रवृत्तिप्रयोजकतावच्छेदकतया सिद्धः इत्येवम् अनतिप्रसक्तः धर्मः। तादृश अनतिप्रसक्तः अखण्डोपाधिपक्षः तत्र प्रवृत्तिप्रयोजकत्वमिति त्यज्यते। प्रवृत्तिनिवृत्ति इत्यादि अन्यतरप्रयोजकत्वेन अवधारितप्रयोजकतावच्छेदकत्वेन सिद्धः धर्मः इति वक्तव्यम्। तथा सति अनतिप्रसक्तं वा इत्येवं वक्तुं शक्यते इत्येवं रीत्या अत्र अस्माभिः पूर्वोक्तः अंशः अत्र व्याख्यानरूपेण अत्र दृष्टः अस्ति। इदानीम् अग्रे मूलं प्रवर्तनानिवर्तनयोः साधारण्य अभावे लक्षणया बोधः। यदि तु प्रवर्तनानिवर्तनासाधारण्येन नैका विषयिता इत्याग्रहः तदा अस्तु निवृत्तिविषयित्वावच्छिन्ने लिङ्गादेर्लक्षणा नैपदं तात्पर्यग्राहकमिति। प्रवर्तनानिवर्तनयोः साधारण्याभावे साधारण्यम् इति नास्ति, साधारण्य अभावे। पूर्वं तावत् प्रवर्तनानिवर्तनयोः साधारण्यम् अभिप्रेत्य विचारः कृतः। तयोः व्यापारत्वम् एकरूपेण वक्तुं शक्यते, उभयसाधारण्येन शक्यतावच्छेदकं पूर्वमुक्तम्। तादृशसाधारण्यं न स्वीक्रियते इति यदि उच्यते तर्हि तत्र लक्षण एव भवता अङ्गीकर्तुं शक्यते। यदि तु प्रवर्तनानिवर्तनासाधारण्येन न एका विषयिता इत्याग्रहः। पूर्वं विषयिताविशेषः इति पक्षः उक्तः आसीत् चतुर्थपक्षे। विषयिताविशेषः इति यदि स्वीक्रियते तत्र विषय इत्यादि सामान्यतः भेदः भवति, तर्हि तत्र विषयितापि भिद्यते। समानविषयकज्ञानीयविषयितयोः अभेदः वक्तुं शक्यते। तद्वत् समानविषयीय विषयितयोः अभेदः नाम समानजातीयत्वं वक्तुं शक्येतापि, परन्तु इदानीं तथा नास्ति। यतोहि प्रवर्तनास्थले प्रवृत्तिर्विषयः, निवर्तनास्थले प्रवृत्त्यभावः विषयः। अतः उभयसाधारण्येन एका विषयिता इति कथं वक्तुं शक्यते इत्येवं नैयायिकैरपि सामान्यतः निरुक्त्यादिग्रन्थेषु विषयिता ऐक्यात् इत्येवं तत्र निरूपणं भवति। ज्ञानयोः विषयः यदि तुल्यः अस्ति समानाकारकत्वे विषयित्वयोः अभेदः इत्येवं सामान्यतः निरूप्यते। अभेदो नाम सामान्यतः एकजातीयमित्यभिप्रायेण विषयितयोरभेदः इत्येवम्। इदं कदा समानाकारकत्वमस्ति चेत्, परन्तु अत्र आकारः यदि समानो नास्ति तर्हि एका विषयिता इति न स्वीक्रियते। ईषद् यदि वैलक्षण्यं जातं तर्हि विषयिताभेदो भवति। यथा इदानीं पर्वतः वह्निमान् इत्यत्र विषयिता कन्या, अनन्तरं धूमवत् वह्निमत् इत्यत्र विद्यमान धूमवत् यद्यत् धूमवत् अथवा अस्तु द्रव्यं वह्निमत् इत्यत्र विद्यमानविषयिता अन्या इत्येवं रूपेण तत्र आकारभेदः अस्ति इति कृत्वा विषयितयोः अपि भेदः वक्तव्यः भवति। तद्वत् अत्रापि आकारभेदः अस्ति। प्रवर्तनास्थले अयमत्र प्रवर्तताम् इत्येवं भवति, निवर्तनास्थले अयमस्मात् कर्मणः निवर्तताम् इत्येवम् आकारः अस्ति। तर्हि आकारभेदः अस्ति इति कृत्वा उभयसाधारण्येन एका विषयिते इति कथं वक्तुं शक्यते, नैव सम्भवति इति
न एकाविषयिता इत्याग्रहः यदि भवद्भिः तथा स्वीक्रियते नैयायिकमतादिषु यथा दृश्यते तदनुरोधेन यदि भवतः स्वीक्रियते चेत् तदा अस्तु निवृत्तिविषयित्वावच्छिन्ने लिङ्गादेर्लक्षणा नैपदं तात्पर्यग्राहकमिति। तर्हि प्रवर्तनायामेव प्रवर्तनासम्बन्धिविषयितायां शक्तिर्भवतु, विषयितायां शक्तिरिति न क्षन्तव्यः, विषयिता शक्यतावच्छेदिका भवतु, प्रवर्तनावृत्तिविषयिता शक्यतावच्छेदिका भवतु नाम। इदानीं यत्र नै वर्तते तादृशस्थले निवृत्तिविषयित्वावच्छिन्ने लिङ्गादेर्लक्षणा, तत्र नै अधिकतया प्रविष्टो भवति। अतः निवृत्तिविषयित्वावच्छिन्ने लिङ्गादेर्लक्षणा अपि स्वीकर्तुं शक्यते। अतः एकाविषयिता इति नास्ति किल, तस्मात् एकत्रैव क्वचित् शक्तिः स्वीकार्य को भवतु चेत् प्रवर्तनायामेव शक्तिर्भवतु इत्येवम्। किं नियामकम् इति चेत् निवर्तनाबोधः नियमेन नै सद्भावे भवति। अतः अधिका काचन सामग्री प्रविष्टा, तस्मात् तद्वशात् तत्र निवर्तना बुध्यते इति वक्तुं शक्यते। यत्र नै नास्ति तर्हि तत्र प्रवर्तना बुध्यते इत्येवं वक्तुं शक्यते। इदानीं सामान्यतः निवर्तनाशक्यार्थः इति यदि उच्यते तर्हि तत्र विजातीयतया निरूपणं, नाम प्रवर्तन यत्र बुध्यते तत्र न्यूना सामग्री इति वक्तव्यम्। नाम अयम् उत्सर्गो न भवति। सामान्यतः उत्सर्गः अपवादस्थले सामग्र्यन्तरं प्रविष्ट, नाम सामग्र्याम् अन्यत् किञ्चित् प्रविष्टं भवति। उदाहरणार्थम् अत्र सामान्यतः द्वितीयक्षणे रूपरसादिकम् उत्पद्यते, पाकेन तु विजातीयं रूपमपि उत्पद्यते। अवयवे यद् रूपमासीत् तदपेक्षया विजातीयं रूपम् अवयविनि उत्पद्यते इत्यपि वक्तुं शक्यते। कदा? पाकः अस्ति चेत्। तदर्थम् अन्या काचन सामग्री अन्वेषणीया। अयं जातः अपवादः। सामान्यतः अवयवे यद् रूपम् अवयविनि तदेव रूपं भवति। अयम् उत्सर्गः द्वितीयादिषु क्षणेषु। अयम् उत्सर्गः। पाकस्थले अन्यदपि रूपम् उत्पद्यते, तर्हि अयम् अपवादः अस्ति। तर्हि अपवादस्थले नियमेन अधिका सामग्र्याम् अधिकः पदार्थः यदा प्रविष्टो भवति तत् अपवादस्थलत्वेन लोके प्रसिद्धं भवति। ईषदन्यथा अपवादः इति नोच्यते, विशेषः इति। सामान्यकार्यकारणभावे सामग्र्यां यावदस्ति तदपेक्षया विशेषकार्यकारणभावे अन्यत् किञ्चित् प्रविष्टं भवति। तर्हि एवं चिन्तयामः, यत्र अन्यत् प्रविष्टं भवति, अधिकं प्रविष्टं भवति, सः विशेषः इति वक्तव्यम्। यत्र तन्न प्रविष्टं भवति तत् सामान्यमिति वक्तुं शक्यते। अहम् इदानीम् ईषत् उल्टा वदन्नस्मि। सामान्यतः कथं, सामग्र्यां यदि किञ्चित् एतद् न्यूनम् ईषत् एवं रीत्या यदि वर्तते तर्हि तत्र किं भविष्यति, सामान्यकार्यकारणभावो भवति। विशेषकार्यकारणभावश्चेत् अधिकं किञ्चित् प्रविष्टं भवति इति लोके दृष्टम्। परन्तु इदानीं निवर्तना क्व बुध्यते? नै समभिव्याहारे एव बुध्यते। तर्हि अधिकमस्ति चेदेव निवर्तना बुध्यते। तस्मात् अयं विशेषः जातः, सामग्र्याम् अधिकं प्रविष्टं, तस्मात् अयं विशेषः जातः। तर्हि उत्सर्गः कः? सामान्यं किम् इति चेत् यत्र नै नास्ति तर्हि सामान्यानुरोधेनैव निर्णयः भवतु, विशेषानुरोधेन निर्णयः मास्तु। अतः उच्यते प्रवर्तनायां शक्तिः, निवर्तनायां लक्षणा इति विनिगमकमस्ति। नाम निवर्तनायां शक्तिर्भवतु प्रवर्तनास्थले इत्यादि वक्तुं न शक्यते। इदं सामान्यतः न भवति। यद् उत्सर्गतः तदनुरोधेन निर्णयः क्रियते। अपवादः स्थलविशेषे एवमस्ति चेत् तत्र सामग्रीविशेषवशात् तथा प्रतीयते इत्यपि वक्तुं शक्यते। अतः सामग्रीविशेषवशात् लक्षणा इत्यपि सुलभतया वक्तुं शक्यते इति कृत्वा उत्सर्गानुरोधेन निर्णयः क्रियते। अतः उक्तं निवृत्तिविषयित्वावच्छिन्ने लिङ्गादेर्लक्षणा भवतु। तत्र किं तात्पर्यग्राहकं? को इदं ग्राह्यमिति चेत् उक्तं नैपदं तात्पर्यग्राहकमिति। विपरीते तु श्रमः अस्ति। यदि निवृत्तिविषयित्वावच्छिन्ने शक्तिः प्रवृत्तिविषयित्वावच्छिन्ने लक्षणा चेत् तात्पर्यग्राहकं किम् इति, तत्र नै अभावः इत्यादि किञ्चित् वक्तव्यम्।
तथा श्रमः अस्ति इति कृत्वा तदपेक्षया सामान्यानुरोधेनैव प्रवर्तनायां शक्तिर्भवति इति पक्षः निरूपितः। कस्यच लिङ्गर्थस्य स्वविषयकज्ञानविशेषजन्य अनुमितिप्रयोज्य अभावप्रतियोगित्वसंसर्गेण आख्यातार्थे कृतावेव अन्वयः नैपदञ्च संसर्गविशेषेऽपि तात्पर्यग्राहकम् इत्येवं। तस्य च निगर्थस्य इदानीं लक्षणया बुद्धा या निवर्तना वर्तते, निवृत्तिविषयत्वावच्छिन्ना या निवर्तना वर्तते, तादृशनिवर्तनायाः कथं तत्र अन्वयः, को अन्वयः इति चेत् कृतावेव अन्वयः, कृतव्येव निवर्तनायाः अन्वयः अस्माभिः स्वीक्रियते। केन सम्बन्धेन इति तदुच्यते। स्वविषयकज्ञानविशेषजन्य अनुमितिप्रयोज्य अभावप्रतियोगित्वसंसर्गेण स्वं निवर्तन तद्विषयकज्ञानम् अयमस्मान् निवर्तताम् इत्याकारक आप्तसमवेत नाम आप्तनिष्ठ तादृश निवर्तनाविष प्रयुक्त अभाव प्रतियोगी कृतिविषयत्वम् इत्यादि हेतुज्ञानम्। ज्ञानविशेषो नाम एतादृशहेतुज्ञानं तादृशहेतुघटितव्याप्तिज्ञानं वा तादृशज्ञानविशेषजन्या अनुमितिः कलञ्जभक्षणम् अनिष्टसाधनम् इत्येवम् अनुमितिर्भवति। तत्प्रयोज्यः तादृश अनुमितिप्रयोज्यः यः अभावः अनिष्टसाधनत्वः इदमपि अस्माभिः स्वीकार्यं। तत्र अतिरात्रि नातिरात्रि षोडशनं गृह्णाति इत्यस्मिन् स्थले तु इतराङ्गैरेव क्रतुमहोपकारसिद्ध्यनुमितिः तत्र भवति, अन्यथा सिद्धत्वानुमितिः। तत्प्रयुक्तः अभावः प्रवृत्त्यभावः अनिष्टसाधनत्वम् अवधार्यते चेत् तत्र तस्मिन् कर्मणि प्रवृत्तिर्न भवति। अनिष्टसाधनत्वमस्ति चेत् इष्टसाधनताज्ञानं प्रतिबद्धं भवति, इष्टसाधनताज्ञानाभावात् प्रवृत्तिर्न भवति इत्येवं वक्तुं शक्यते। अतः प्रवृत्त्यभावः प्रयुक्तो भवति। अतः अनुमितिप्रयोज्यः यः अभावः प्रवृत्त्यभावस्तत्प्रतियोगित्वं प्रवृत्तौ अस्ति इति कृत्वा एवं रूपेण संसर्गेण आख्यातार्थे लिङ्गर्थस्य निवर्तनायाः अन्वयः। क्रतुमहोपकारसिद्ध्यनुमितिः यदि उच्यते न इतराङ्गैरेव क्रतुमहोपकारसिद्ध्यनुमितिः नाम तादृश उपकारः षोडशी अधिरात्रसम्बन्धी षोडशिग्रहण अजन्यः उपकारः षोडशिग्रहण अतिरिक्त नाम षोडशिग्रहणं यद्वर्तते तादृशषोडशिग्रहण अतिरिक्त अङ्गजन्यः षोडशिग्रहण अजन्यत्वे सति प्रधानोपकारत्वात् इत्येवम् अनुमानम् इति स्वीक्रियते। तर्हि इतराङ्गैरेव जन्यते इति कृत्वा तत्र किं भविष्यति, अन्यथा सिद्धत्वज्ञानं जातम्, अनुमितिरेव अन्यथा सिद्धत्वविषयिका जाता, तर्हि तदुत्पादने पुरुषाः प्रवृत्तिर्न भवति। अन्यथा सिद्धत्वम् इति ज्ञातं चेत् पुनः तत्र इष्टसाधनता ज्ञानं पुनः प्रतिपद्यते, तेन अभावः प्रवृत्त्यभावः सम्पद्यते। तादृश अभावः स्य प्रतियोगी अस्ति कृतिः इति तादृश अभावप्रतियोगित्वसंसर्गेण आख्यातार्थे कृतौ निवर्तन अन्वेति इति वक्तुं शक्यते। कृतावेव अन्वयः नाम तत्र तदर्थम् आख्यातेन निवृत्तिर्लक्ष्यते अभावः लक्ष्यते इत्यादि किञ्चित् नास्ति। नाम एवम् आशयः, विधिस्थले आख्यातस्य कृतौ शक्तिः, कृतिः अर्थः, शक्त्या बुध्यमानः कृतिपदार्थः अर्थः, निवर्तनास्थले निषेधस्थले आख्यातेन कृत्य अभावः लक्ष्यते, तस्मिन् अभावे निवर्तन अन्वेति इत्यपि भवद्भिर्न शङ्कनीयम्। कृतावेव अन्वयः, अन्यत्र अन्वयो नास्ति। तत्र अभावे अन्वयः इति युष्माभिर्न शङ्कनीयं, कृतव्येव अन्वयः। नैपदञ्च संसर्गविशेषेऽपि तात्पर्यग्राहकम्। यथा लिङ्गर्थविशेष उन्नयने लिङ्गर्थः कः, लिङ् शब्देन प्रवर्तना बुध्यते, प्रवर्तनायां शक्तिः अस्ति, परन्तु नै समभिव्याहारे निवर्तना बुध्यते, निवर्तनायां लक्षणायां तथा तात्पर्यग्राहकत्वम् अङ्गीकृतं नै शब्दस्य। यथा तद्वत् संसर्गविशेषेऽपि तात्पर्यग्राहकं भवति। प्रकृते इदानीम् अभावघटितः यः संसर्गः वक्तव्यः सः नैवशात् भविष्यति इत्येवं, नै समभिव्याहारः अस्ति इति कृत्वा भवति। अतः तादृश अभावघटितसंसर्गं प्रति नयः तात्पर्यग्राहकत्वम् अङ्गीकृत्य
तादृशसंसर्गेण पुनः नयः तात्पर्यग्राहकत्वम् अङ्गीकृत्य लिङ्गर्थेन लिङ्गालक्षितः यः अर्थः निवर्तन सा कृतौ अन्वेति इति यदि वक्तुं शक्यते तर्हि काचन अनुपपत्तिरस्मिन् पक्षे नास्ति इति। कृतवेव इत्यनेन अत्र आख्यातेन पुनः प्रवृत्त्यभावः लक्ष्यते इत्यादि न चिन्त्यम्। नैसमभिव्याहारस्थले लिङ्गा विवर्तना लक्षिता आख्यातेन प्रवृत्त्यभावः लक्ष्यते इत्यादि न युज्यते इत्यभिप्रायः। व्याख्यानं विषयिताविशेषः लिङ्गर्थः इति पक्षाभिप्रायेण तृतीयः पक्षः आदिमपक्षद्वये अत्र विचारः संवृत्तः अतिप्रसक्तमनतिप्रसक्तं वा इति। इदानीं तृतीयः पक्षः विषयिताविशेषः शक्यतावच्छेदिका भवति इत्येवं पक्षः तद् पक्षानुरोधेन उच्यते। लिङ्गर्थ इति पक्षाभिप्रायिणः यदि तु इति निवृत्तिविषयित्वावच्छिन्ने लक्षणा इत्येवं पङ्क्तिरस्ति निवृत्तिविषयके इत्यर्थः। एवञ्च यथा लोके इच्छालिङ्गर्थः वेदे त्वलौकिकप्रेरणायां लक्षणा स्वीकृता तथा अत्रापि विषयिताविशेषे लिङ्गशक्तिः निषेधस्थले तु निवृत्तिविषयत्वावच्छिन्ने निवृत्तिविषयके लक्षणा भवतु। सर्वत्राप्येकरूप्येण भाव्यम् इति नियमो न इति भावः। यथा तत्र चतुर्थे पक्षे प्रवर्तनास्थले शक्यतावच्छेदकं किम् इत्यत्र यश्चतुर्थः पक्षः वस्तुतस्तु इच्छात्वम् इत्येवं पक्षः यः आसीत् तस्मिन् पक्षे तावत् लोकानुरोधेन उच्यते इति वैदिकस्थले अलौकिकप्रेरणायां लक्षणा इति पक्षः उक्तः आसीत्। यथा तत्र चतुर्थपक्षे यथा अस्ति स्थितिः तद्वत् लोके इच्छालिङ्गर्थः वेदे त्वलौकिकप्रेरणायां लक्षणा लोकानुरोधेन इच्छात्वं शक्यतावच्छेदकं भवतु वैदिकस्थले च अलौकिकप्रेरणायां लक्षणा स्वीक्रियते इति पक्षः कश्चन आगतः अस्ति चतुर्थः पक्षः आसीत् इति यथा उच्यते तथा अत्रापि विषयिताविशेषे लिङ्गशक्तिः विषयिताविशेष इत्यनेन प्रवर्तना निष्ठविषयिताविशेषः प्रवर्तनायां विद्यमानविषयिता अयमेव विशेषः तादृशविषयितायां लिङ्गशक्ति विषयिताविशेषे विषयिताविशिष्टे इति वक्तुं शक्यते विषयिताविशेषविशिष्टे इत्येवं यतोहि विषयिता शक्यतावच्छेदिका अस्ति लिङ्गशक्ति नाम विषयिताविशेषविशिष्टे लिङ्गशक्तिः निषेधस्थले तु निवृत्तिविषयत्वावच्छिन्ने निवृत्तिविषयत्वावच्छिन्ने नाम तादृशनिवृत्तिविषयिता या वर्तते तादृशविषयिताश्रये वस्तुतः निवृत्तिविषयके नाम तादृशनिवारणपदार्थे लक्षणं भवतु इत्येवम् अनेन सर्वत्रापि एकरूप्येण भाव्यमिति निर्बन्धो नास्ति। यथा भवद्भिश्चतुर्थपक्षे लोकानुरोधेन इच्छा स्वीकृता इच्छायां शक्तिः स्वीकृता अलौकिकप्रेरणा इच्छारूपिणी नास्ति तर्हि तत्र लक्षणा भवतु एकरूप्येण अन्वयेति निर्बन्धः नास्ति इति तर्हि लक्षणा भवतु इति यथा उक्तं तद् तत्रापि उत्सर्गानुरोधेन सामान्यानुरोधेन प्रवर्तनायां शक्तिर्भवतु निषेधस्थले निवर्तनायां लक्षणा भवतु इति वक्तुं शक्यते ऐकरूपेण भाव्यमिति निर्बन्धः नास्ति इति निषेधस्थले विध्यर्थभूतव्यापारस्य न विधिवाक्ये इव प्रयोज्यत्वसम्बन्धेन भावनान्वयः किन्तु नयः तात्पर्यग्राहकत्वस्य सत्त्वात् स्वप्रयोज्य अभावप्रतियोगित्वेन इत्याह तस्य च लिङ्गर्थस्येति निषेधस्थले विध्यर्थभूतव्यापारस्य अन्वयः कथं भवति केन सम्बन्धेन अन्वयः भवति इति वक्तव्ये तस्य च लिङ्गर्थस्य इत्येवम् आरब्धम् तत्र यथा प्रवर्तनान्वयकाले प्रयोज्यत्वसम्बन्धः आसीत् तद्वदत्र न भवति विध्यर्थभूतव्यापारस्य न विधिवाक्ये इव प्रयोज्यत्वसम्बन्धेन भावनान्वय विध्यर्थभूतव्यापारः निषेधस्थले विध्यर्थभूतव्यापारः निवर्तना तस्याः निवर्तनायाः यथा विधिवाक्ये प्रयोज्यत्वरूपसम्बन्धः स्वीक्रियते तद्वत् निवर्तनास्थलेपि प्रयोज्यत्वरूपसम्बन्धः स्वीक्रियते इति वक्तुं न शक्यते यतोहि अधः विशेषत्वेन कृतिरस्ति निवर्तना प्रयुक्ता कृतिरिति न भवति इति कृत्वा किन्तु नयः तात्पर्यग्राहकस्य सत्त्वात्
तात्पर्यग्राहकीभूतः नै शब्दः अस्ति इति कृत्वा स्वप्रयोज्य अभावप्रतियोगित्वेन स्वं निवर्तना तत्प्रयोज्यः अभावः प्रवृत्त्यभावः तत्प्रतियोगित्वमस्ति इत्येवं सर्वमभिप्रेत्य तस्य च लिङ्गर्थस्य निषेधस्थलीयलिङ्गर्थव्यापारस्य इत्यर्थः। तस्य च लिङ्गर्थस्य नाम निषेधस्थलीयः यः लिङ्गर्थः तस्य व्यापाररूपः यः लिङ्गर्थः तस्य इत्येवमर्थः। तत्र सम्बन्धस्य विवरणं क्रियते स्वविषयक ज्ञानविशेषजन्य अनुमितिप्रयोज्य अभावप्रतियोगित्वमिति सम्बन्धविशेषः उक्तः। विवरणं स्वं लिङ्गर्थव्यापारः निवर्तन स्वविषयकज्ञानविशेषः नैसमभिव्याहारः अस्ति कृत्वा अयमस्मात् निवर्तताम् इत्याकारक इच्छाविषयकज्ञानम् स्वं निवर्तन तद्विषयकज्ञानं नाम अयमस्मात् निवर्तताम् इत्याकारक इच्छा विषयकज्ञानं तादृशज्ञान इच्छाविषयकज्ञानं तादृश आत्मसंवेदनं सर्वं वक्तव्यम् तादृश आकारक आप्तनिष्ठ अथवा हिताहित प्रतारणाद्यजन्य हिताहितोपदेशजनकनिष्ठ तादृश व्यापारविषयभूत अभावप्रतियोगी कृतिविषयत्वम् इत्येवं तावत्पर्यन्तं गन्तव्यम् अस्तु तज्जन्य अनुमितिः तादृशहेतुज्ञानजन्य अनुमितिः कलञ्जभक्षणमनिष्टसाधनम् इत्यनुमितिः अनिष्टसाधनत्वसाध्यक अनुमितिः तत्प्रयोज्यः अस्ति तादृश अनुमितिरस्ति इति कृत्वा प्रवृत्त्यभावः प्रयुज्यते तत्प्रयोज्यः प्रवृत्त्यभावः तत्प्रतियोगित्वं कृतौ तादृश अभावप्रतियोगित्वं कृतमस्ति तेनेन संसर्गेण इत्यर्थः अन्वयः इति अत एव तस्य निवर्तनारूपत्वसिद्धिः तादृश अन्वयवशादेव प्रवृत्त्यभावप्रयोजकत्वं द्योतितं भवति तस्मात् निवर्तनारूपः विध्यर्थः इत्येवं वक्तुं शक्यते वस्तुतः लक्षणा स्वीकृता तथापि इति निवर्तनारूपत्वसिद्धिः स्पष्टं चेदं भाट्टदीपिकायां षष्ठे प्रतिषेधेषु अकर्मत्वात् इत्यधिकरणे अयमंशः तत्र निरूपितः एव अस्ति प्रतिषेधेषु अकर्मत्वात् इत्यस्मिन् अधिकरणे तन्नेतादृशसंसर्गविशेषलाभः कथम् इत्यत आह नैपदं चेति तत्र अभावघटितः संसर्गः भवता निरूप्यते तत्र अयं संसर्गविशेषो वा भवता कथं लभ्यते भवतां कथा लभ्यते इत्यस्य कथं भवता उन्नीयते इत्येवं तत्र नै इत्यस्य तात्पर्यग्राहकत्वम् अङ्गीकृत्य उच्यते इत्येवं संसर्गविशेषेऽपीत्यपि शब्देन निवर्तनायां तात्पर्यग्रहणं लिङ्गः लक्षणायामपि तात्पर्य लिङ् शब्देन यदा लक्षणा स्वीक्रियते निवर्तनानां तदंशेऽपि अस्य तात्पर्यग्राहकत्वम् अस्ति नै शब्दस्य सम्बन्धविशेषे सम्बन्धः अभावघटितः अपेक्षते इति सम्बन्धविशेष प्रापकत्वमपि तस्मिन्नप्यंशेन यः तात्पर्यग्राहकत्वमस्ति अपि कारेण उभयोः समुच्चयः द्योत्यते इत्येवं रीत्या अत्र वक्तुं शक्यते ऐकरूप्यमेव अपेक्षते इति निर्बन्धः नास्ति अतः लक्षणया निवर्तनाः बोधः इत्यपि स्वीकर्तुं शक्यते इति दृष्टम् तदग्रिम एतदनुरोधेन कथं तत्र शाब्दबोधो भवति अनुमितिश्च कथं जायते इत्यादि निरूपणमस्ति तत् अग्रिमकक्षायां भवतु नमस्कारः